श्रीललिता अष्टोत्तरशतनामावली ॐ ऐं ह्रीं श्रीं गजताचलशृङ्गार्गमध्यस्थाय नमः ॐ ऐं ह्रीं श्रीं हिमाचलमहावंशपावनाय नमः ॐ ऐं ह्रीं श्रीं शङ्कराधाङ्गसौन्दर्यशरीरायै नमः ॐ ऐं ह्रीं श्रीं लसन्मरकतस्वच्छविग्रहायै नमः ॐ ऐं ह्रीं श्रीं महातिशयसौन्दर्यलावण्याय नमः ॐ ऐं ह्रीं श्रीं शशाङ्कशेखरप्राणवल्लभायै नमः ॐ ऐं ह्रीं श्रीं सदा पञ्चदशात्मैक्यस्वरूपायै नमः ऐं ह्रीं श्रीं वज्रमाणिक्यकनकिरीटायै नमः ॐ ऐं ह्रीं श्रीं कस्तूरीतिलकोल्लासिनिटलायै नमः ॐ ऐं ह्रीं श्रीं भस्मरेकाङ्कितलसन्मकुटायै नमः ॐ ऐं ह्रीं श्रीं विकचाम्बोरुहदळालोचनाय नमः ॐ ऐं ह्रीं श्रीं शरच्चाम्बेयपुष्पाभनासिकायै नमः ॐ ऐं ह्रीं श्रीं लसत्काञ्चनताटङ्कयुगलायै नमः ॐ ऐं ह्रीं श्रीं मणिदर्पणसङ्कासकपोलायै नमः ॐ ऐं ह्रीं श्रीं ताम्बूलपूरितस्मेरवदनायै नमः ॐ ऐं ह्रीं श्रीं सुपक्वदाडिमीबीजरदनाय नमः ॐ ऐं ह्रीं श्रीं कम्बुपूगासमच्चाय कन्धराय नमः ॐ ऐं ह्रीं श्रीं स्थूलमुक्ताफलोदारसुहारायै नमः ॐ ऐं ह्रीं श्रीं गिरीशबद्धमाङ्गल्यमङ्गलायै नमः ॐ ऐं ह्रीं श्रीं पद्मपासां कुशलसत्कराब्जायै नमः ॐ ऐं ह्रीं श्रीं पद्मकैरवमन्दारसुमालिन्यै नमः ॐ ऐं ह्रीं श्रीं सुवर्णकुम्भयुग्माभसुकुचायै नमः ॐ ऐं ह्रीं श्रीं रमणीयचतुर्बाहुसंयुक्तायै नमः ॐ ऐं ह्रीं श्रीं कनकाङ्गदकेयूरभूषितायै नमः ॐ ऐं ह्रीं श्रीं बृहत्सौवर्णसौन्दर्यवसनाय नमः ॐ ऐं ह्रीं श्रीं बृहन्नितम्बविलस्सज्जघनायै नमः ॐ ऐं ह्रीं श्रीं सौभाग्यजातशृङ्गारमध्यमायै नमः ीं श्रीं दिव्यभूषणसन्दोहरञ्जितायै नमः ॐ ऐं ह्रीं श्रीं पारिजातगुणाधिक्यपदाब्जायै नमः ॐ ऐं ह्रीं श्रीं सुपद्मरागसङ्कासचरणायै नमः ॐ ऐं ह्रीं श्रीं कामकोटिमहापद्मपीठस्थायै नमः ॐ ऐं ीं श्रीं श्रीकण्ठनेत्रकुमुदाचन्द्रिकायै नमः ॐ ऐं ह्रीं श्रीं सचामरमावाणीविराजितायै नमः ॐ ऐं ह्रीं श्रीं भक्तरक्षणदाक्षिण्यकटाक्षायै नमः ॐ ऐं ह्रीं श्रीं भूते सलिङ्गनोद्भूतपुलकाङ्ग्यै नमः ॐ ऐं ह्रीं श्रीं अनङ्गजनकापाङ्गवीक्षणायै नमः ॐ ऐं ह्रीं श्रीं ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमः ॐ ऐं ह्रीं श्रीं सचिमुख्यामरुवधूसेवितायै नमः ॐ ऐं ह्रीं लीलाकल्पितब्रह्माण्डमण्डलायै नमः ॐ ह्रीं श्रीं अमृतादिमहाक्तिसम्मृतायै नमः ॐ ऐं ह्रीं श्रीं एकातपत्रसाम्राज्यदायिकायै नमः ॐ ऐं ह्रीं श्रीं सनकादिसमाराध्यपादुकायै नमः ॐ ऐं ह्रीं श्रीं देवर्षिभिच्छुयामानावैभवायै नमः ॐ ऐं ह्रीं श्री कलशोद्भवदूर्वासपूजितायै नमः ॐ ऐं ह्रीं श्रीं मत्तेभवक्त्र षड्वक्त्रावत्सलायै नमः ॐ ऐं ह्रीं श्रीं मध्यवर्त्यै नमः ॐ ऐं ह्रीं श्रीं चितग्निकुण्डसम्भूतासुदेहायै नमः ॐ ऐं ह्रीं श्रीं सशाङ्कण्डसंयुक्तमकुटायै नमः ॐ ऐं ह्रीं श्रीं मत्तहंसवधूमन्दगमनायै नमः ॐ ऐं ह्रीं श्रीं वन्दारुजनसन्दोहवन्दितायै नमः ॐ ऐं ह्रीं श्रीं अन्तर्मुखजनानन्दफलदायै नमः ॐ ऐं ह्रीं श्रीं पतिव्रताङ्गनाभीष्टफलदायै नमः ॐ ऐं ह्रीं श्रीं आव्याजकरुणापूरपूरितायै नमः ॐ ऐं ह्रीं श्रीं नितान्तसच्चिदानन्दसंयुक्तायै नमः ॐ ऐं ह्रीं श्रीं सहस्रसूर्यसंयुक्तप्रकाशाय नमः ॐ ऐं ह्रीं श्रीं रत्नचिन्तामणिगृहमध्यस्थायै नमः ॐ ऐं ह्रीं श्रीं हानिवृद्धिगुणाधिक्यरहिताय नमः ॐ ऐं ह्रीं श्रीं महापद्माटवीमध्यनिवासाय नमः ॐ ऐं ह्रीं श्रीं जगत्स्वप्नासु शुक्तीनां साक्षिभूत्यै नमः ॐ ऐं ह्रीं श्रीं महापापौघपानां विनाशिन्यै नमः ॐ ऐं ह्रीं श्रीं दुष्टभीतिमहाभीतिभञ्जनायै नमः ॐ ऐं ह्रीं श्रीं समस्तदेवधनुजप्रेरकायै नमः ॐ ऐं ह्रीं श्रीं समस्तहृदयभोजनिलयायै नमः ॐ ऐं ह्रीं श्रीं अनाहतमहापद्ममन्दिरायै नमः ॐ ऐं ह्रीं श्रीं सहस्रारसरोजातवासितायै नमः ॐ ऐं ह्रीं श्रीं पुरस्थायै नमः ॐ ऐं ह्रीं श्रीं गायत्री सावित्री सन्नुतायै नमः ॐ ऐं ह्रीं श्रीं पदाब्जायै नमः ॐ ऐं ह्रीं श्रीं लोपामुद्रार्चिता श्रीमच्चरणायै नमः ॐ ऐं ह्रीं श्रीं सहस्ररतिसौन्दर्यशरीराय नमः ॐ ऐं ह्रीं श्रीं भावनामात्रसन्तुष्टहृदयायै नमः ॐ ऐं ह्रीं श्रीं सत्यसम्पूर्णविज्ञानसिद्धिदायै नमः ॐ ऐं ह्रीं श्रीं श्रीलोचनाकृतोल्लासफलदायै नमः ॐ ऐं ह्रीं श्रीं श्रीसुधाब्दीमणिद्वीपामध्यगायै नमः ॐ ऐं ह्रीं श्रीं दक्षाध्वराभिनिर्भेदसाधनायै नमः ॐ ऐं ह्रीं श्रीं श्रीनाथसोदरीभूतशोभितायै नमः ॐ ऐं ह्रीं श्रीं चन्द्रशेखरभक्तात्तिभञ्जनायै नमः ॐ ऐं ह्रीं श्रीं सर्वोपापविनिर्मुक्तचैतन्यायै नमः ीं श्रीं नामपारायणाभीष्टफलदायै नमः ॐ ऐं ह्रीं श्रीं सृष्टिस्थितिरोदानासङ्कल्पायै नमः ॐ ऐं ह्रीं श्रीं श्रीषोडसाक्षरीमन्त्रमध्यगायै नमः ॐ ऐं ह्रीं श्रीं अनाद्यन्तस्वयंभूतदिव्यमूर्त्यै नमः ॐ ऐं ह्रीं श्रीं भक्तहंसपर्यामुख्यवियोगायै नमः ॐ ऐं ह्रीं श्रीं मातृमण्डलसंयुक्तलितायै नमः ॐ ऐं ह्रीं श्रीं भण्डदैत्यामहासत्त्वनाशनायै नमः ॐ ऐं ह्रीं श्रीं क्रूरभण्डाशिरच्छेदनिपुणाय नमः ॐ ऐं ह्रीं श्रीं धा च्युतासुरादीसासुखदायै नमः ॐ ऐं ह्रीं श्रीं कण्ठनायै नमः ॐ ऐं ह्रीं श्रीं रक्ताक्षरक्तजिह्वादिशिक्षणायै नमः ॐ ऐं ह्रीं श्रीं महिषासुरदौर्भीर्यनिग्रहायै नमः ॐ ऐं ह्रीं श्रीं अभ्रकेशामहोत्साककारणाय नमः ॐ ऐं ह्रीं श्रीं महेशयुक्तनटनातत्पराय नमः ॐ ऐं ह्रीं श्रीं निजभद्रुमुखाभोजचिन्तनायै नमः ॐ ऐं ह्रीं श्रीं वृषभध्वजविज्ञानभावनायै नमः ॐ ऐं ह्रीं श्रीं जन्ममृत्युजरारोगभञ्जनाय नमः ॐ ऐं ह्रीं श्रीं विधेयमुक्तविज्ञानसिद्धिदायै नमः ॐ ऐं ह्रीं श्रीं कामक्रोधादिषड्वर्गनाशनाय नमः ॐ ऐं ह्रीं श्रीं राजराजार्चितपदसरोजाय नमः ॐ ऐं ह्रीं श्रीं सर्ववेदान्तसंसिद्धसुतत्वाय नमः ॐ ऐं ह्रीं श्रीं श्रीवीरभक्तविज्ञाननिधानायै नमः ॐ ऐं ह्रीं श्रीं अशेषदुष्टधनुजसूदनाय नमः ॐ ऐं ह्रीं श्रीं साक्षात् श्री दक्षिणामूर्तिमनोज्ञायै नमः ॐ ऐं ह्रीं श्रीं हयमेधाग्रसम्पूज्यमहिमायै नमः ॐ ऐं ह्रीं श्रीं दक्षप्रजापतिसुतावेषाढ्यायै नमः ॐ ऐं ह्रीं श्रीं सुमभाणेक्षुकोदण्डमण्डितायै नमः ॐ ऐं ह्रीं श्रीं नित्ययौवनमाङ्गल्यमङ्गलायै नमः ॐ ऐं ह्रीं श्रीं महादेवसमायुक्तलीलायै नमः महा। ॐ ऐं ह्रीं श्रीं महादेवरतौत्सुक्यमहादेव्यै नमः महा। इति श्रीललिताष्टोत्तरसतनामावळीसमाप्तः